सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु रे अस्य श्रीललितासहस्रनामस्तोत्रमालामन्त्रस्य वशिन्यादिवाग्देवता ऋषयः अनुष्टुप्छन्दः श्रीललिता परमेश्वरी देवता श्रीमद्वाग्भवकूटेति बीजम् मध्यकूटेति शक्तिः शक्तिकूटेति कीलवम् श्रीलिता महात्रिपुरसुन्दरी प्रसाद चिन्तितफलावाप्त्यर्थे जपे विनियोगः ध्यानम् सिन्दूरारुणविग्रहाम् त्रिनयनाम् माणिक्यमौलिस्फुरत्तारानायकशेखराम् स्मितमुखी मापीनवक्षोरुहा पाणिभ्या मलिपूर्णरत्नचषकम् रक्तोत्पलम् बिभ्रती सौम्याम् रत्नघटस्थरक्तचरणाम् रक्तचरणाम् ओ श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाषाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुको दण्ड पञ्च

वक्त्रलक्ष्मी परीवाह चलन्मीना भलोचना नव चम्पक पुष्पाभना दण्ड विराजिता ताराकान्ति तिरस्कारि नासाभरण भासुरा कदम्ब मञ्जरी क्लुप्त कर्णपूर मनोहरा ताटङ्कयुगलीभूत तपनोडुपमण्डला पद्मरागशिलादर्श परिभावि कपो लभूः नव विद्रुमबिम्बश्रीण्यक्कारिरदनच्छदा शुद्धविद्याङ्कुराकार द्विजपङ्क्तिद्वयोज्वला कर्पूरवीटिकामोद समाकर्षद्दिगन्तरा निजसल्लापमाधुर्य विनिर्भर्त्सित कच्छपि मानसा अनाकलितसादृश्यचुबुक विराजिता। कामेश बद्ध माङ्गल्यसूत्रशोभितकन्धरा कनकाङ्गदकेयूर कमनीय भुजान्विता रत्नग्रैवेय चिन्ता मुक्ता फलान्विता कामेश्वर प्रेम मनि प्रतिपनस्तनी।

माणिक्यमकुटाकार जानुद्वय विराजिता इन्द्रगोप परिक्षिप्त स्मरतूणा भजङ्घिका गूढगुल्फा कूर्म पृष्ठ सञ्छन्न नमज्जन गुणा पदद्वय प्रभाजाल पराकृत सरोरुहा मराली मन्द गमना महालावण्यशेवधिः सर्वा ऋणानपद्याङ्गी सर्वा भरणभूषिता शिव कामेश्वराङ्गस्था शिवा स्वाधीन वल्लभा पञ्च महापद्माटवी संस्था कदम्बवनवासिनी सुधासागरमध्यस्था मध्यस्था कामाक्षी कामदायिनी देवर्षिगणसङ्घातस्तूयमानात्मवैभवा भण्डासुरवधोद्युक्त शक्ति सेना समन्विता सम्पत्करी समारूढ सिन्धुर